श्री महागणपति सहस्रनाम स्तोत्रम्। व्यास उवाच कथं नाम्नां सहस्रं स्वं गणेश उपदिष्टवान् शिवाय तन्ममाचक्ष्व लोकानुग्रह तत्पर। ब्रह्मोवाच देवदेवः पुराराते पुरत्रयजयोद्यमे अनर्चनात् गणेशस्य जातो विज्ञाकुलः किल। मनसा स विनिर्धार्य ततस्तद्विघ्नकारणम् महागणपतिं भक्त्या समभ्यच्य यथाविधि विघ्नप्रशमनोपायमपृच्छदपराजितः। सन्तुष्टः पूजया शम्भोर्महागणपति स्वयं सर्वविघ्नैकहरणं सर्वकामफलप्रदम्। ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपति सहस्रनाममाला मन्त्रस्य महागणपति ऋषिः अनुष्टुप् छन्दः। श्रीमहागणपतिर्देवता गम्बीजम् ॐ शक्तिः स्वाहा कीलकम्। श्रीमहागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशम् पशुपतिसुतमीशं विघ्नराजं नमामि। स्तोत्रम् गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोदामोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीरोर्मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शालकः संमितोमितः कूष्माण्डसामसम्भूते तुच्चयोधोच्चयो जयः भूपतिर्भुवनपते भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गृणिः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पोषदन्तभिः उमाङ्ककेलिकुतुकी मुक्तिदः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः दैत्यश्रीपादहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्णमित्तः दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डधरः खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदसनो भालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावः उमाङ्गमलजो गौरी तेजो भूस्वद्धुनीभवः यज्ञकायो महानादो गिरिवश्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा कुकुप्श्रुतिः
ब्रह्माण्डकुम्भश्चिद्व्योमफालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽन्यर्कसोमतृक् गिरीन्द्रैकरदो धर्माधर्मोष्टः सामबृंहितः ग्रहस्य दशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्वाङ्गुलीकस्तारकानकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुर्धसृजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयी तनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः सद्भक्तध्याननिगडत्पूजावारीनिवारितः प्रतापीकस्य पशुतो गणपोऽविष्टपे बले यशस्वी धार्मिकस्वोजा प्रथमेश्वरः चिन्तामणिद्वीपपति कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीभोगदाभूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरो रत्नं सत्या नित्यावतंसितः सविज्ञनासिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्पः संवृत्तपाष्णिकः पीनजङ्घः श्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गसंव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयश्चूर्पकर्णो निबिडमस्तकः स्तबकाकारुकुम्भाक्रो रत्नमौलिर्नरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्मोष्ठपल्लवः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैककरः साङ्गी बीजापूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुक्तरायुधः पूर्णपात्रीकम्बुधरो विधृतालिसमुत्ककः मातुलुङ्गधरश्चोतकलिकाभृत्कुटारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः अतिसुन्दरीनाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितसंवृद्धः श्रीरुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिकृतधौर्मुख्यदुर्मुखः विघ्नसम्पल्लवोपज्ञसेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्र श्रीरधिष्ठितवसुन्धरः वसुन्धरामदोन्नद्धमहाशङ्खनिधिप्रभुः नमद्वसुमती मौलिमहापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखा पवननन्दनः अग्रप्रत्यग्रनयनो दिव्यास्त्रा
वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजिताचितपादाब्जो नित्या नित्यवतंसितः विलासिनी कृतोल्लासः सौण्डे सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिनिषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी कामनः काममालिनी केळिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्रे मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम् अप्रतज्ञोक्षयो जय्यो नाधारो नामयोमलः अमोघसिद्धिरद्वैतमघोरो प्रमिताननः अनाकारोऽब्धिभूम्यग्निबलज्ञो व्यक्तलक्षणः आधारपीठ आधार आधाराधेयवच्चितः आखुकेतन आशापूरक आखुमहारथः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इत्मप्रिय इडाभाग इडाधामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत इतिः ईशणात्रयकल्पान्त ईहा मात्रविवच्चितः उपेन्द्र उडुभृन्मौलिरुण्डेरकबलिप्रियः उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः उच्चस्वानोष्मलमद ऊहापोहदुरासदः ऋग्यजुस्सामसम्भूतिर्वृद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभः स्फुणत्रयविमोचकः लुप्तविज्ञस्वभक्तानां लुप्तशक्तिः सुरद्विषा लुप्तश्रीर्विमुखाचानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिलदैत्यश्रीरेधिकाखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरम्मदसमोन्मेष ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कारवोचस्वानोषधीपतिः औदार्यनिधिरौद्धत्यधुर्य औन्नत्यनिस्वनः अङ्कुशस्सुरनागानामङ्कुशस्सुरविद्विषाम् अस्समस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दिकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकार कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गखातान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः घण्टाघर्करिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरसुहृच्चण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्तामणिचर्वणलालसः छन्दश्छन्दो वपुश्छन्दो दुर्लक्षश्छन्दविग्रहः जगत्योनिजगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलझलोल्लसत्तानझङ्कारी भ्रमराकुलः टङ्कारस्फारसम्रावष्टङ्कारिमणिनूपुरः ठत्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डोडाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदित
चतुर्थौ कोडुण्डिविनायकः तत्त्वानां परमं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुप्रियः स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्विपघटो देवाथन्मृगजाकृतिः धनधान्यपतिधन्यो धनदोधरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः पुरानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणतात्तिनिवारणः फलहस्तः फणिपतिभेत्कारफाणितप्रियः बाणाचिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्माचितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचेत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणाचितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लट्टुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रनिवारणः विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः शब्दब्रह्मसमप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शिखरेश्वरः षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजं सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सतसद्भक्तिदायकः साक्षी समुद्रमथनः स्वसंवेद्य स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक् हव्यो हुतप्रियो हर्षो हृल्लेखामन्त्रमध्यगः क्षेत्राधिपक्षमा भर्ता क्षमा परपरायणः क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः धर्मप्रदोद्धतत्कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकारकः लवस्त्रुटिकलाकाष्ठा निमेषस्तत्परक्षणः घटिमुहूर्तं प्रहरो दिवानक्तमहर्निशं पक्षो मासोयनं वर्षं युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारः करणमंसकं लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दकविज्जीवो बुधो भौमः शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् घोरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णु शिवो रुद्रः ईशः शक्तिः
सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्या पशवः खगाः समुद्रः सरितः शैलाः भूतं भव्यं भवोद्भवः साङ्ख्यं पातञ्जलं योगः पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसत्व्यक्त्यमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट्वौषट्वषण्णमः ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकानेकस्वरूपधृक् विरूपोद्विभुजोद्व्यक्षोद्विरुदोद्वीपरक्षकः द्वैमातुरोद्विवदनो द्वन्द्वातीतो द्वयादिगः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दंशश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतश्चतुर्थीतिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाप्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूरः षट्कर्मनिरतः षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दोमोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्तिसमुद्रश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रियः नवनागासनाध्यासी नवनिध्यनुशासित नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः एकादशादिभिरुद्रैस्तुत एकादशाक्षरः द्वादशोत्तण्डदोत्तण्डो द्वादशान्तनिकेतनः त्रयोदशाभिधा भिन्नविश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यश्चतुर्दशजगत्प्रभुः सामपञ्चदश पञ्चदशी शीतांशुनिर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कलासप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः
चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशति तारेशः सप्तविंशति योगकृत् द्वात्रिंशत् भैरवाधीशश्चतुस्त्रिंशन्महाप्रदः षट्त्रिंशत् तत्त्वसम्भूतिरष्टत्रिंशत् कलातनुः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशत् विष्णुशक्तिशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दस्य तत्हृतिः शतपत्रायतेक्षणः शतानीकशतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणकृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवाभवाद्धुष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते वै यः पठेत् प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संयमनं विश्वसंवादो वादपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यत ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्याभिवृद्धिश्च सत्कृतस्य जपात् भवेत् वश्यं चतुर्विधं नृणां जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वस्यार्थं सदा सस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनं शाकिनीडाकिनी रक्षो यक्षो रगभयापहम् साम्राज्यसुखदं चैव समस्तरिपुमर्दनं समस्तकलहध्वंसी दग्धबीजप्ररोहणं दुःखप्रशमनं क्रुद्धस्वामिचित्तप्रसादनं षट्कर्माष्टमहासिद्धित्रिकालज्ञानसाधनं परकृत्योपशमनं परचक्रविमर्दनं सङ्ग्रामरङ्गे सर्वेषामिदमेकं जयावहम् सर्ववन्ध्यात्वदोषज्ञं गर्भरक्षैककारणं पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदं देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गृहं जहाति श्रीर्यत्रायं पठ्यते स्तवः क्षयकुष्ठप्रमेहार्मो भगन्धरविशूचिकाः गुल्मं प्लीहानमस्मानमतिसारं महोदरं कासं श्वासमुदावर्तं शूलशोकादिसम्भवं शिरोरोगं वमिं हिक्कां गण्डमालामरोचकं वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगं दोषादिसम्भवं सर्वं प्रशमयत्यासस्तोत्रस्यास्य सकृज्जपात् सकृत्पाठेन संसिद्धिस्त्रीसूत्रपतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये महागणपतिस्तोत्रं सकामप्रजपन्निदम् इच्छितान् सकलान् भोगानुपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यै व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्म सर्वादिसत्मसु
कामरूपः कामगतिः कामतो विचरन्निह भुक्त्वा यथेप्सितान् भोगानभीष्टान् सह बिन्धुभिः गणेशानुचरो भूत्वा महागणपतिः प्रियः नन्दीश्वरादिसानन्दे नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्रनिर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेशतत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंस्थितः निरन्तरोदितानन्दे परमानन्दसंविदे विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः यो नामभिर्पुनेदेतैरर्चयेत् पूजयेन्नरः राजानो वस्यतां यान्ति रिपवो यान्ति दासतां मन्त्रा सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम नभस्येमासि शुक्लायां चतुर्थ्यां मम जन्मनि दुर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण जुहुयात् भक्तिसंयुतः तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम् इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकं स्वच्छन्दचारिणाप्येष येनायं धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरत्युष्टकोटिभिः पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मी सन्निधत्ते निरन्तरम् अकिञ्चनोऽपि मत्प्राप्तिचिन्तको नियतासनः जपेत्तु चतुरो मासान् गणेशार्चन तत्परः दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञापारमेश्वरी गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्लक्षप्रदक्षिप्रप्रसादनः अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः शिवः काश्यपो नन्दनो वाचा सिद्धो डुण्ढिविनायकः मोदकैरेभिरत्रैकविंशत्यानामभिः पुमान् यस्तौति मद्गतमनाममाराधन तत्परः स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः इति श्रीगणेशपुराणे उपासनाखण्डे महागणपतिप्रोक्तं श्रीमहागणपतिसहस्रनामस्तोत्रं सम्पूर्णम् अनिवार सिद्धं प्रदाय देवं श्रीगणनायकस्य नमामि माणिक्य मकुटादिधरेल देवं विघ्नविनायक मनसा स्मरामि ओंकार गणपति गणेश्वरायं श्रीगणनायकस्य नमामि अनाथ बन्धुं श्रीगणनाथं विघ्नविनायक मनसा स्मरामि कमनीय विग्रह करुणादिवालं श्रीगणनायकस्य नमामि श्रीकाणिपाकं वरसिद्धिनाथं विघ्नविनायक मनसा स्मरामि परब्रह्मरूप प्रचण्ड देहं श्रीगणनायकस्य नमामि महादेवशूलं महदैत्यनाशं विघ्नविनायक मनसा स्मरामि नमस्ते नमस्ते श्रीगणनाथं श्रीगणनायकस्य नमामि नमस्ते नमस्ते विघ्ननायकं विघ्नविनायक मनसा स्मरामि वन्दार मन्दार विन्दुभूषणं श्रीगणनायकस्य नमामि अमन्दानन्द सन्दोह बन्धुं विघ्नविनायक मनसा स्मरामि गजाननं दूतगणादिविनुतं श्रीगणनायकस्य नमामि शोकनाशनं गणपतिपादं विघ्नविनायक मनसा स्मरामि नरगणपूजित पादपङ्कजं श्रीगणनायकस्य नमामि
महादेवसुतं गुरुगुहनोत्तं विघ्न विनायक मनसा स्मरामि मूषिकवाहनमोदकप्रियं गणनायक शिरसा नमामि वसिष्ठवाम देवादिवन्दितं विघ्न विनायक मनसा स्मरामि विचित्राकारं भक्तोपकारं गणनायक शिरसा नमामि आश्रितजनपरिपालकदेवं विघ्न विनायक मनसा स्मरामि हरिद्रगणपति विघ्ननाशनं गणनायक शिरसा नमामि लम्बोदरं श्यामतनुं गणेशं विघ्न विनायक मनसा स्मरामि सृष्टिगणपतिं सन्तानदातं गणनायक शिरसा नमामि उद्दण्डगणपतिम् अधिकारप्राप्तं विघ्न विनायक मनसा स्मरामि ऋणविमोचकं गणपतिस्मरणं गणनायक शिरसा नमामि कार्येषु जयं डुण्डिगणपतिं विघ्न विनायक मनसा स्मरामि सिंहगणपतिं सन्तुष्टहृदयं गणनायक शिरसा नमामि शुभयोगप्राप्तिं योगगणपतिं विघ्न विनायक मनसा स्मरामि अनुग्रहसिद्धिं दुर्गागणपतिं गणनायक शिरसा नमामि विकटविनायक विघ्ननिवारणं विघ्न विनायक मनसा स्मरामि विघ्नगणपतिं विघ्नवारणं गणनायक शिरसा नमामि क्षिप्रगणपतिं सत्यप्रसन्नं विघ्न विनायक मनसा स्मरामि हेरम्भगणपति कार्यकौशलं गणनायक शिरसा नमामि लक्ष्मीगणपतिम् ऐश्वर्यप्राप्तं विघ्न विनायक मनसा स्मरामि विजयगणपतिं विजयकारकं गणनायक शिरसा नमामि नृत्यगणपतिं कलाकौशलं विघ्न विनायक मनसा स्मरामि ऊर्ध्वगणपति आनन्दसिद्धिं गणनायक शिरसा नमामि एकाक्षरगणपतिं वैरिवर्जितं विघ्न विनायक मनसा स्मरामि श्रीवरगणपतिं वरप्रदातं गणनायक शिरसा नमामि त्र्यक्षरगणपतिं सर्वसमृद्धिं विघ्न विनायक मनसा स्मरामि चिदानंद चांद्राय शांताय कुभ्यं गणनायक शिरसा नमामि अगजा प्रियसुत षण्मुख सोदरं विघ्न विनायक मनसा स्मरामि आगम विनुतम् आनंद हृदयं गणनायक शिरसा नमामि बालगणपतिं सत्पुत्रदातं विघ्न विनायक मनसा स्मरामि तरुण गणपितं ऐश्वर्यदातं गणनायक शिरसा नमामि भक्त गणपितं भक्तवत्सलं विघ्न विनायक मनसा स्मरामि वीर गणपतिं शत्रुनाशनं गणनायक शिरसा नमामि शक्ति गणपतिं शक्तिप्रदातं विघ्न विनायक मनसा स्मरामि द्विज गणपतिं ज्ञानप्रदायं गणनायक शिरसा नमामि सिद्धि गणपति अभिवृद्धिकारं विघ्न विनायक मनसा स्मरामि कारीन्द्रननङ्कृत कन्दर्पमानं गणनायक शिरसा नमामि वन्दे गणेशं भुजङ्गभूषणं विघ्न विनायक मनसा स्मरामि विश्वम्भर संस्थितं लोकरक्षकं गणनायक शिरसा नमामि श्रीलम्बोदरां विशालाक्षं विघ्न विनायक मनसा स्मरामि श्रीशङ्करात्मजं सुरवन्द्यपादं गणनायक शिरसा नमामि विघ्नापहारं सिद्धिविनायकं विघ्न विनायक मनसा स्मरामि सत्पद्मराग मणिवर्णकान्तिं गणनायक शिरसा नमामि श्रीसिद्धिबुद्धि चर्चितपादं विघ्न विनायक मनसा स्मरामि सिन्दूरशोभितं गम्भीरदेहं गणनायक शिरसा नमामि भवबन्धशोकविनाशकारणं विघ्न विनायक मनसा स्मरामि
బాలసూర్య ప్రభం బాలగణాధిపం శ్రీ గణనాయక శిరస నమామి భక్త విఘ్నేశం వీర విజ్ఞకం విఘ్న వినాయక మనస స్మరామి శక్తి విఘ్నేశం ధ్వజగణాధిపం శ్రీ గణనాయక శిరస నమామి ఉచ్చిష్ట నాయకం శ్రీ గణనాథం విఘ్న వినాయక మనస స్మరామి శ్రీ విఘ్నరాజం క్లిప్త నాయకం శ్రీ గణనాయక శిరస నమామి కేరంభనాదం లక్ష్మీ గణపతిం విఘ్న వినాయక మనస స్మరామి మహావిఘ్నేశం భువనేశ గణపతిం శ్రీ గణనాయక శిరస నమామి గుణాతీతమానందమాకార శూన్యం విఘ్న వినాయక మనస స్మరామి చిదానంద చాంద్రాయ శాంతాయ కుభ్యం శ్రీ గణనాయక శిరస నమామి విభూషైక భూషం భవద్వంశ హేతుం విఘ్న వినాయక మనస స్మరామి త్రైలోక్య మోహన శ్రీ విఘ్నరాజా శ్రీ గణనాయక శిరస నమామి వినాయక దేవా అగ్ర పూజిత విఘ్న వినాయక మనస స్మరామి పరమానందాయ దయా స్వరూప శ్రీ గణనాయక శిరస నమామి సిద్ధ స్వరూప హే దివ్య దేహ విఘ్న వినాయక మనస స్మరామి బహుశాస్త్ర పండిత సౌమ్య స్వరూప శ్రీ గణనాయక శిరస నమామి జ్ఞాన నేత్రాయ విజ్ఞాన దీప విఘ్న వినాయక మనస స్మరామి పుణ్యమూర్తయే హే పాపనాశ శ్రీ గణనాయక శిరస నమామి కరుణా సాగర జ్ఞాన ప్రదాతం విఘ్న వినాయక మనస స్మరామి సత్సంగ నిరతాయ సద్గుణ దీప శ్రీ గణనాయక శిరస నమామి పరబ్రహ్మ స్వరూప వేదాంత వేద్య విఘ్న వినాయక మనస స్మరామి తుండి గణపతి దాక్షిణ్య దీప శ్రీ గణనాయక శిరస నమామి పింగళ గణపతి పరమాత్మ దేవ విఘ్న వినాయక మనస స్మరామి హరిద్ర గణపతి దారిద్ర్య నాశ శ్రీ గణనాయక శిరస నమామి ప్రసన్న గణపతి ప్రణవ స్వరూప విఘ్న వినాయక మనస స్మరామి వాతాపి గణపతి ఆరోగ్యదాత శ్రీ గణనాయక శిరస నమామి కేరంభ గణపతి ఆనందదాత విఘ్న వినాయక మనస స్మరామి వక్రతుండ గణపతి హే వరద హస్త శ్రీ గణనాయక శిరస నమామి వరసిద్ధి గణపతి కాణిపాక నిలయ విఘ్న వినాయక మనస స్మరామి చింతామణి గణపతి చిదానంద రూప శ్రీ గణనాయక శిరస నమామి సంకష్టహారాయ సంకట గణపతి విఘ్న వినాయక మనస స్మరామి గం గం గణపతి గజముఖ దేవా శ్రీ గణనాయక శిరస నమామి ఉత్తిష్ట గణపతి శరణం ప్రపత్యే విఘ్న వినాయక మనస స్మరామి లక్ష్మీ గణపతి ఐశ్వర్యదాత శ్రీ గణనాయక శిరస నమామి ఓంకార గణపతి అద్వైత రూప విఘ్న వినాయక మనస స్మరామి సిద్ధి గణపతి చితి చిద్విలాస శ్రీ గణనాయక శిరస నమామి వీర గణపతి మహాబలాయ విఘ్న వినాయక మనస స్మరామి శక్తి గణపతి శక్తి ప్రదాత శ్రీ గణనాయక శిరస నమామి నృత్య గణపతి సంగీతలోల విఘ్న వినాయక మనస స్మరామి మహాగణపతి మంగళ రూప శ్రీ గణనాయక శిరస నమామి బీజ గణపతి బ్రహ్మాండనాథ విఘ్న వినాయక మనస స్మరామి గంభీర విక్రమ గణపతి దేవా శ్రీ గణనాయక శిరస నమామి ఉపోద్భవ దేవ కాణిపాకేశ విఘ్న వినాయక మనస స్మరామి విఘ్న విహరాయ భజే మహేత్వం శ్రీ గణనాయక శిరస నమామి శ్రీమద్గణేశ కరుణారవాల విఘ్న వినాయక మనస స్మరామి భస్మ విలేపన భవ భయనాశ శ్రీ గణనాయక శిరస నమామి మూషిక వాహన మునిజన వంద్య విఘ్న
వినాయక మనసా స్మరామి అద్వైతామృత పరమార్థ రూప శ్రీ గణనాయక శిరసా నమామి తత్వమసిత్యాది వాక్య స్వరూప విఘ్న వినాయక మనసా స్మరామి ధరణిధర శుభ మోక్ష నాయక శ్రీ గణనాయక శిరసా నమామి నానామణిగణ భూషణ నిర్గుణ విఘ్న వినాయక మనసా స్మరామి సత్పద్మరాగ మణివర్ణ రూప శ్రీ గణనాయక శిరసా నమామి పాశాంకుశధరం శ్రీ గణనాథం విఘ్న వినాయక మనసా స్మరామి కృష్ణజీనం నాద యజ్ఞోపవీతం శ్రీ గణనాయక శిరసా నమామి పాలేందు శకలం ఆనంద రూపం విఘ్న వినాయక మనసా స్మరామి చిత్ర విచిత్ర మాలాభూషితం శ్రీ గణనాయక శిరసా నమామి మూషికోత్తమ మారుహ్య దేవం విఘ్న వినాయక మనసా స్మరామి సిద్ధి ప్రదాతం శ్రీ గణనాథం శ్రీ గణనాయక శిరసా నమామి సింధూరవర్ణం శివశక్తి తేజం విఘ్న వినాయక మనసా స్మరామి మార్తాండ తేజ మంగళ రూప శ్రీ గణనాయక శిరసా నమామి మౌనీంద్ర వందిత ముని జన పోష విఘ్న వినాయక మనసా స్మరామి గుణిస్యాగచర్యం గణాధీశ వీర్యం శ్రీ గణనాయక శిరసా నమామి జలద్భక్త కుండం చతుర్బాహుదండం విఘ్న వినాయక మనసా స్మరామి గణానామదీశం గుణానం సదీశం శ్రీ గణనాయక శిరసా నమామి మదశ్రావి గండం నీలచంద్ర ఖండం విఘ్న వినాయక మనసా స్మరామి చిదానందకాయం సదా మత్సహాయం శ్రీ గణనాయక శిరసా నమామి అజస్రణపాయం ధ్వజం చ ప్రమేయం విఘ్న వినాయక మనసా స్మరామి మూషికరూఢ మహదాయ సఖ్య శ్రీ గణనాయక శిరసా నమామి భుజంగాదిరాజ శూరకర్ణపూరం విఘ్న వినాయక మనసా స్మరామి కనద్భూతి రుద్రాక్ష రత్న విభూషం శ్రీ గణనాయక శిరసా నమామి తపోయోగి వర్యం కృపోధారచర్యం విఘ్న వినాయక మనసా స్మరామి ప్రమదాయ ప్రథమాయ పరమేశ్వరాయ శ్రీ గణనాయక శిరసా నమామి శశివర్ణ శోభిత చతుర్భుజాయ విఘ్న వినాయక మనసా స్మరామి ప్రసన్న వదనాయ ఆనంద రూప శ్రీ గణనాయక శిరసా నమామి సదాత్మ రూపం సకలాదిభూతం విఘ్న వినాయక మనసా స్మరామి చిదానంద రూపం శ్రీ గణనాథం శ్రీ గణనాయక శిరసా నమామి భజే విఘ్నరాజ భవానీ తనయ విఘ్న వినాయక మనసా స్మరామి చతుర్బాహుయుక్తం చిదానంద సక్తం శ్రీ గణనాయక శిరసా నమామి జగత్ ప్రాణ వీర్యం జన ప్రాణ శౌర్యం విఘ్న వినాయక మనసా స్మరామి సురాభీష్టకార్యం సదాక్షోభ్య ధైర్యం శ్రీ గణనాయక శిరసా నమామి శ్రియకార్య సిద్ధే మహామహిమ బుద్ధే విఘ్న వినాయక మనసా స్మరామి సుప్రదీప్తాయ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి నిధయే నమః శ్రీ గణనాథ విఘ్న వినాయక మనసా స్మరామి మహానుభావ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి మాన్యా నమః శ్రీ గణనాథ విఘ్న వినాయక మనసా స్మరామి మహాకాలాయ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి మహాబలాయ శ్రీ గణనాథ విఘ్న వినాయక మనసా స్మరామి హేరంబాయ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి మహోదరాయ శ్రీ గణనాథ విఘ్న వినాయక మనసా స్మరామి మహావీరాయ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి వేద స్వరూపాయ శ్రీ గణనాథ విఘ్న వినాయక మనసా స్మరామి గజాననాయ శ్రీ గణనాథ శ్రీ గణనాయక శిరసా నమామి
गणाध्यक्ष श्री गणनाथ विघ्न विनायक मनसा स्मरामि विघ्नराजाय श्री गणनाथ श्री गणनायक शिरसा नमामि विनायकाय श्री गणनाथ विघ्न विनायक मनसा स्मरामि विघ्नहारिणे श्री गणनाथ श्री गणनायक शिरसा नमामि वैमातुराय श्री गणनाथ विघ्न विनायक मनसा स्मरामि विनुकाय नमः श्री गणनाथ श्री गणनायक शिरसा नमामि प्रमुखाय नमः श्री गणनाथ विघ्न विनायक मनसा स्मरामि सुमुखाय नमः श्री गणनाथ श्री गणनायक शिरसा नमामि पुत्रे नमः श्री गणनाथ विघ्न विनायक मनसा स्मरामि सिद्धि गणपति शिवशक्ति तनया श्री गणनायक शिरसा नमामि आदि पूज्याय देवादिदेवा विघ्न विनायक मनसा स्मरामि लंबोदर चंद्र गर्भोपहारी श्री गणनायक शिरसा नमामि पंचहस्ताय हे पापनाशा विघ्न विनायक मनसा स्मरामि वैमतुराय श्री गणनाथ श्री गणनायक शिरसा नमामि प्रसन्न वदन परमेश पुत्र विघ्न विनायक मनसा स्मरामि गणपति देवा गौरी तनया श्री गणनायक शिरसा नमामि गणनाथ देवा अनाथ बंधो विघ्न विनायक मनसा स्मरामि अखिलांड कोटि ब्रह्मांडनाथ श्री गणनायक शिरसा नमामि आनंद रूपा अनाथनाथ विघ्न विनायक मनसा स्मरामि ओंकार रूपा हे वक्रतुंड श्री गणनायक शिरसा नमामि कात्यायनी तनया आनंद हृदय विघ्न विनायक मनसा स्मरामि संपाद्यत्यष्ट फलदान मूर्ते श्री गणनायक शिरसा नमामि तापत्राय हरण प्रदित प्रभाय विघ्न विनायक मनसा स्मरामि करुणैक सिंधो कारुण्यमूर्ति श्री गणनायक शिरसा नमामि हेरंभ मंगल आनंद रूपा विघ्न विनायक मनसा स्मरामि वेदांत वेद्या महनीय मूर्ते श्री गणनायक शिरसा नमामि श्री विघ्नराजा पार्वती पुत्र विघ्न विनायक मनसा स्मरामि वरसिद्धि नायक हे विघ्नराजा श्री गणनायक शिरसा नमामि कीरवाणी बृंद पादा पूजिता विघ्न विनायक मनसा स्मरामि